स्वाहा ओम स्वाहा इदं प्रविष्टि गुरुवे इदं न मम श्री गौर आविर्भाव विमिष्टं निर्दिष्ट सज्जन प्रिय वैष्णव सार्वभौम श्री जगन्नाथ नमः ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं प्रविष्टि गुरुवे इदं न मम वंशकल्पतरुभ्यश्च कृपा सिन्धु एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं सर्व वैष्णवेभ्यो इदं न मम नमो महावदन्नाय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरतीशे नमः ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं न महाप्रभु इदं न मम पंचदत्त आत्मकं कृष्ण भक्त स्वरूपं भक्त अवतरण भक्त का नमामि भक्ति शक्तिकं ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं पंचदत्त इदं न मम जगत्पते गोपेश गोपिका कान्त राधाकान्त नमस्ते ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं श्रीकृष्ण इदं न मम तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुदेव नमामि हरिप्रिये ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं राधाराणीदं न मम जयोतं सुरतोपं मम मन्दर मन्दरगोति मत्सर्वस्व पदं भुज राधा मदन मोहन ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं समंगि देव इदं न मम दिव्याद वृन्दावन कल्पद्रुमाधव श्रीमद्रत्नागार सिंहासनस्थौ श्री श्रीदाशील गोविंद देवौ पृष्ठलिप्पिसेव्य मानव शरणमि ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं अभिदधिदं न मम श्रीमन्रसम्ब वंशी वाटकस्थित कर्षण वेणुं सा गोपी गोपीनाथस्य अस्तन ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं प्रज्वलितेदेव इदं न मम जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासदि गौर भक्तवृंद ओम स्वाहा ओम स्वाहा ओम स्वाहा इदं पंचतत्तदं न मम हरे कृष्ण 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 हरे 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 राम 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 हरे हरे ओम स्वाहा ओम स्वाहा ओम स्वाहा हरे कृष्ण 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 हरे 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 राम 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 हरे हरे ओम स्वाहा ओम स्वाहा ओम स्वाहा हरे कृष्ण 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 हरे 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 राम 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 हरे हरे ओम।